श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे नमः सस्मिञ्जराय त्रिशीमते पथीनां पतये नमो नमो अभृशाय विद्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टायसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः शूद्र नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय